इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् प्रयागराज महाकुम्भः समुदीयमानस्य भारतस्य सहैव विविधतायाम् एकतायाः भावनां प्रकटीकरोति। विदेशमन्त्री डॉ एस जयशंकरः असन्तुलित शक्तेः निराकरणार्थं निष्पक्ष सुदृढ अन्ताराष्ट्रिय व्यवस्थायाः आह्वानं कृतवान्। केन्द्रीय मन्त्री प्रह्लाद जोशी प्रोक्तवान् यत् महाराष्ट्र सर्वकारः नागपुर हिंसायां संलग्नान् जनान् विरुध्य कार्याचरणं करिष्यति। गजायाम् आरात्रिपर्यन्तम् इस्राएल देशस्य वायुसंघातेन 400 जनाः मृत्युमुपगताः। नासा अमेरिकी अंतरिक्षयात्रिणौ सुनीता विलियम्स बुच विल्मोर इत्येतौ गृहीत्वा ड्रैगन अंतरिक्षयानं श्वः प्रातः शीघ्रमेव भूमावतरिष्यति। अपि च अद्य इंग्लैंड देशस्य वॉल्वरहैम्पटन नगरे कबड्डी विश्वचषक प्रतिस्पर्धायां भारतीय महिला पुरुष वर्गयोः स्पर्धा भविष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् प्रयागराज महाकुम्भेन समुदीयमानस्य भारतस्य भावना प्रकाशिता। एवमेव सम्पूर्ण विश्वेन भारतस्य शक्तिः समवलोकिता। प्रधानमन्त्रिणा महाकुम्भमाधारीकृत्य लोकसभायां भाषणमपि प्रदत्तम्। अनेकता में एकता भारत की विशेषता है, ये हम हमेशा कहते आए हैं, ये हमने हमेशा महसूस किया है और इसी के विराट रूप का अनुभव हमने प्रयागराज महाकुंभ में किया है। हमारा दायित्व है कि अनेकता में एकता की इसी विशेषता को हम निरंतर समृद्ध करते रहें। श्री मोदी उक्तवान् यत् यदा सम्पूर्णं विश्वं विविध समाह्वानानि सम्मुखीकुर्वदासीत् तदा एकतायाः भव्य प्रदर्शनेनैव राष्ट्रस्य महत्तमा शक्तिः प्रदर्शिता। तेन विविधतायामेकतायाः भावना दृढयितुं ध्यानमपि आकर्षितम्। पूरे विश्व ने महाकुंभ के रूप में भारत के विराट स्वरूप के दर्शन किए। सबका प्रयास का यही साक्षात स्वरूप है। जनता जनार्दन के संकल्पों के लिए जनता जनार्दन की श्रद्धा से प्रेरित महाकुंभ था। महाकुंभ में हमने हमारी राष्ट्रीय चेतना के जागरण के विराट दर्शन किए हैं। जलसंग्रहणस्य महत्त्वं प्रकाशयन् प्रधानमन्त्रिणा प्रोक्तं यत् भारतस्य बह्व्यः नद्यः सन्ति याः संकटापन्नाः सन्ति। तेन महाकुम्भात् प्रेरणा सम्प्राप्य नद्योत्सवस्य विस्तारार्थमपि बलं प्रदत्तम्। प्रधानमन्त्रिणा उक्तं यत् अयमुत्सवः भावि वंशं जलसंग्रहणस्य महत्त्वविषये प्रेरयिष्यति। महाकुम्भस्य सफलतायां योगदानं प्रदत्तवद्भ्यः समेभ्योऽपि प्रधानमन्त्रिणा स्वकीयाः शुभकामनाः निवेदिताः। श्रीमोदिनः वक्तव्यानन्तरं सदसि विपक्षी सदस्यैः कोलाहलः समाचरितः। एवं प्रश्नो विहितः यत् केन नियमेन प्रधानमन्त्रिणे वक्तुम् अनुमतिः प्रदत्ता। अध्यक्षेण ओम बिरला इत्यनेन स्पष्टीकृतं यत् नियमेषु एतादृशः प्रावधानः वर्तते यत् प्रधानमन्त्री एवं केन्द्रीय मन्त्रिणश्च सदसि स्वीय वक्तव्यम् उपस्थापयितुं शक्नुवन्ति। कोलाहलस्य यथावत् प्रवर्तमाने सति अध्यक्षेण सदनस्य कार्यजातं मध्याह्नं यावत् स्थगितम्। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः निष्पक्ष सुदृढ अन्ताराष्ट्रिय व्यवस्थामालक्ष्य बलं प्रदत्तवान्। सः अद्य नवदिल्ल्यां रायसीना संवादस्य सत्रं सम्बोधयन् उक्तवान् यत् सुदृढ वैश्विक व्यवस्थायाः अनुपस्थितिः न केवलं शक्तिशाली देशान् उपकरोति अपितु अल्पशक्तियुतान् देशानपि समाह्वानानि सम्मुखीकर्तुं सशक्तान् करोति। श्री जयशंकरः कश्मीर राज्ये पाकिस्तानस्य अवैध आधिपत्येन सह भारतस्य संप्रभुता क्षेत्रीय अखण्डतायाः उल्लेखमपि विहितवान्। The longest standing illegal presence, occupation of a territory by another country pertains to India. What we saw in Kashmir. Now we went to the UN. What was an invasion was made into a dispute. So the attacker and the victim were put on par. Who were the culpable parties? UK, Canada, Belgium, Australia, USA.
रायसीना संवादे प्रवदन्त्या अमेरिकायाः राष्ट्रिय गुप्तचर निदेशिकया तुलसी गबार्ड इत्यनया निमन्त्रणार्थं प्रधानमन्त्रिणे नरेन्द्रमोदिने स्वकीया कृतज्ञता प्रकटीकृता। सहैव स्वीय यात्रावधौ सम्पादिताः रचनात्मक चर्चाः अपि प्रकाशिताः। केन्द्रीय मन्त्री प्रह्लाद जोशी प्रोक्तवान् यत् महाराष्ट्र सर्वकारः नागपुर हिंसायां संलग्नान् जनान् विरुध्य कार्याचरणं करिष्यति। संसदः बहिः वार्ताहरैः सह वार्तालापं कुर्वन् जोशीवर्यः प्रोक्तवान् यत् राज्य सर्वकारः परिस्थितिं कुशलतया निर्वहति। ठाणेनगरस्य शिवसेना इत्यस्य सांसदेन नरेश महास्के इत्यनेन इयं दुर्घटना विपक्षस्य षड्यन्त्रम् इति आरोपितम्। सः एतदपि उक्तवान् यत् अन्वेषणे सूचना प्राप्ता यत् बहिस्थैः जनैः एषा हिंसा प्रसारिता। अत्रान्तरे कांग्रेस पक्षस्य सांसदः प्रमोद तिवारी नवदिल्ल्यां सञ्चारमाध्यमेन प्रोक्तवान् यत् नागपुरे शान्तिः भवेत् सहैव अपराधिनः दण्डिताः भवेयुः। शिवसेना पक्षस्य सांसदः प्रियंका चतुर्वेदी आरोपितवती यत् नूतन सर्वकारस्य सत्तायां राज्यस्य विधिव्यवस्था पतनाभिमुखं गच्छति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। गजायाम् आरात्रिपर्यन्तम् इस्राएल देशस्य वायुसङ्घातेन 400 जनाः मृत्युमुपगताः। इस्राएल देशस्य सेनया कथितं यत् युद्धविरामस्य वार्तायाः विफलानन्तरं ते व्यापकाक्रमणं कुर्वन्तः सन्ति। अन्तरिक्षयात्रिणौ सुनीता विलियम्स बुच विल्मोर इत्येतौ गृहीत्वा ड्रैगन अन्तरिक्षयानं श्वः प्रातः शीघ्रमेव भूमावतरिष्यति। एतौ यात्रिणौ 9 मासादप्यधिकं कालं यावत् अन्ताराष्ट्रिय अन्तरिक्षस्थानके अवरुद्धौ आस्ताम्। एतौ प्रातः 35:10 अन्तरिक्षस्थानकात् विनिर्गतौ सहैव 17 होरात्मिकायां यात्रायां वर्तेते। नासा संस्थया विज्ञापितं यत् यानं प्रातः 27:03 भूमावतरणं करिष्यति। भारत न्यूजीलैंड देशौ रक्षा शिक्षा क्रीडा औद्योगिकी वनविज्ञान सहितेषु 5 सन्धिषु हस्ताक्षरं कृतवन्तौ। उभावपि पक्षौ अधिकृतार्थिक परिचालन परक पारस्परिक मान्यता सन्धीनामपि आदान प्रदानं विहितवन्तौ। उभौ देशौ मुक्त व्यापार सन्धिमाश्रित्य सहैव विशेषज्ञ कुशल श्रमिकाणां च गतिशीलतां सौविध्ययुतां च विधातुं वार्तोपक्रमं समुद्घोषितवन्तौ। न्यूजीलैंड देशः इंडो पैसिफिक महासागराणां संकल्पोपक्रमे सम्मिलितः। अनेन सह आपत्प्रतिकार आधारभूत संघस्य सदस्यतामपि प्राप्नोत्। प्रधानमन्त्रिणा नरेन्द्रमोदिना ह्यः नवदिल्ल्यां न्यूजीलैंड देशस्य स्वीय समकक्षेण क्रिस्टोफर लक्सन इत्यमुना सह वार्ता साधिता। चर्चावधौ भारत न्यूजीलैंड देशयोः मध्ये विभिन्न पक्षानाश्रित्य चर्चा समभवत्। स्वीय वक्तव्ये श्रीमोदिना प्रोदीरितं यत् तैः द्विपक्षीय सम्बन्धानां विभिन्न पक्षेषु विस्तृत चर्चा कृता। सहैव उभाभ्यामपि पक्षाभ्यां सुरक्षा सहयोगं दृढीकर्तुं निर्णयो विहितः। प्रधानमन्त्रिणा प्रोक्तं यत् उभयोः देशयोः मध्ये पारस्परिकरूपेण लाभयुतां मुक्तव्यापारसन्धिमालक्ष्य वार्तालापस्य निर्णयो सञ्जातः, येन परस्पर व्यापारः निवेशश्च संवर्धिष्यते। स्वीये वक्तव्ये श्रीलक्सन इत्येषः प्रोक्तवान् यत् उभावपि पक्षौ पारस्परिकरूपेण लाभयुतायै मुक्तव्यापारसहभागितायै तत्परौ स्तः। अद्य इंग्लैंड देशस्य वॉल्वरहैम्पटन नगरे कबड्डी विश्वचषक प्रतिस्पर्धायां भारतीय महिला पुरुषवर्गयोः स्पर्धा भविष्यति। भारतीय महिला वर्गस्य स्पर्धा वेल्स देशेन सह भारतीय समयानुसारं 5:30 समारब्धा। सहैव भारतीय पुरुषवर्गस्य स्पर्धा स्कॉटलैंड देशेन सह 10:30 भविष्यति। ह्यः भारतेन वॉल्वरहैम्पटन नगरे पुरुषवर्गीये द्वन्द्वे इटली दलं 64-22 इत्येतैः अंकैः पराजित्य अनेन विजयेन सह अस्याः प्रतियोगितायाः शुभारम्भो कृतः इति वार्ताः।